ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सबैमा जय श्री राधे। आज पनि मैले हजुरहरूलाई श्रीमद् भागवतको प्रथम स्कन्द अन्तर्गत 9औं अध्याय श्रवण गराउनको लागि उपस्थित भइसकेको छु। आउनुहोस् अब पाठ पारायण श्रवण गरौँ। ओम नमो भगवते वासुदेवाय। अथ नवमोऽध्यायः। सूत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवत्सया ततो विनशनं प्रागाद् यत्र देवव्रतोपतात् तदा ते भ्रातरः सर्वे सदस्वहे शरणभूषितेः अन्वगच्छन् रथैर्विप्रा व्यासधौम्यादयस्तथा भगवानपि विप्रर्षे रथेन स धनञ्जयः शतैर्व्यरुचत नृपः कुबेरैः गुह्यकैः दृष्ट्वा निपतितं भूमौ दिव्यश्च्युतमिवामरं प्रणेमुः पाण्डवा भीष्मं सानुगः सहचक्रिणां तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तमा राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवं पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाजः सशिष्यो रेणुकासुतः वसिष्ठ इन्द्र प्रमदस्त्रितोग्रित्समदोषितः कक्षीवान् गौतमोत्रिश्च कौशिकौथ सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलः शिष्यैरुपेता आजग्मः कश्यपाङ्गिरसादयः तान् समेतान् महाभागानुपलभ्य वसत्तमः पूजयामास धर्मज्ञो देशकालविभागवेत् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वराम् हृदयस्थं पूजयामास माययोपात्तविग्रहां पाण्डुपुत्रानुपासेनान् प्रश्रय प्रेमसङ्गतान् अव्याचष्टानुरागाश्रैरन्धीभूतेन चक्षुषा अहो कष्टमहो न्यायं यद्यूयं धर्मनन्दनः जीवितुं नार्हतः क्लिष्टं विप्रधर्माच्युताश्रयः संस्थितेति रथे पाण्डौ पृथा बालप्रजाबलः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती मोह सर्वं कालकृतं मन्ये भवतां च यदप्रियं सपालो यद्वशे लोको वायोरिवघनाबलिः यत्र धर्मसतो राजा गदा पाणिर्वृकोदरः कृष्णो स्त्रीगाण्डिवं चापं सुहृत्कृष्णस्ततो विभात् नह्यस्य कर्हिचिद्राजन् पुमान् वेदविदित्सितां यद्विजिज्ञासया वियुक्ता मुह्यन्ति कवयोऽपि तस्मादिदं दैवतन्त्रं व्यवस्य भरतर्षभा तस्यानुविहितो नाथ पाहि प्रजः प्रभो एष वै भगवान् साक्षात् आद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरति वृष्णिसो अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षिर्नारदः साक्षात् भगवान् कपिलो नृपा यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमाम् अकरोः सचिवं दूतं सौहृदादथ सारथिं सर्वात्मनः समदृशो यद्वैश्यानहं कृते तत्कृतं मतिवैषम्यं निरवध्यस्य न क्वचित् तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितां यन्मे संस्त्यजतः साक्षात् कृष्णो दर्शनमागतः भक्त्या वेश्या मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः सदेव देवो भगवान् प्रतीक्षताम् कलेवरं यावदिदं हिनोम्यहम् प्रसन्नः सारुणलोचनोल्लसन् मुखाम्बुजो ध्यानपथश्चतुर्भुजः सूत उवाच युधिष्ठिरस्तदाकर्ण्य शयानं सरपञ्जरे अपृच्छद्विधान् धर्मान् ऋषीणां चानुसृण्वतान् पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमं वैराग्यरागोपाधिभ्यः माम्नातो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागसः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सहोपायान् यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववेत् धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्युर्वाञ्छितस्तुत्तरायणः तदोपसंहृत्य गिरा सहस्रणेर्विमुक्तसङ्गा